श्रीकृष्णद्वादशनामस्तोत्रम् किं ते नाम सहस्रेणा विज्ञातेन तवार्जुना तानि नामानि विज्ञाय नरपापै प्रमुच्यते प्रथमं तु हरिं विन्द्याद् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पञ्चमं वेदगर्भं तु षष्ठं च मधुसूदनं सप्तमं वासुदेवं च चा। वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं विन्द्याद् द्वादशं श्रीधरं तथा एतानि द्वादशनामानि विष्णुप्रोक्ते विधीयते सायं प्रातपदे नित्यं तस्य पुण्यफलं शृणु चान्द्रायणसहस्राणि कन्यादानशतानि च चा, अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशया अमायां पौर्णमास्यां च द्वादश्यां तु विशेषता നിത്യം സർവപാപൈ ശ്രീകൃഷ്ണ ദ്വാദശനാമ സ്ത്രോത്രം ഞാനിവിടെ മൂന്ന് പ്രാവശ്യം പറഞ്ഞിട്ടുണ്ട് ഇത് മൂന്ന് പ്രാവശ്യം ജപിക്കുന്നത് വളരെ നല്ലതാണ് നാമ സഹസ്രേണ तानि नामानि विज्ञाय नरपापय प्रमुच्यते प्रथमं तु हरिं विन्द्याद् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेद् पञ्चमं वेदगर्भं तु षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं विन्द्याद् द्वादशं श्रीधरं तथा एतानि द्वादशनामानि विष्णुप्रोक्ते विधीयते सायं प्रातपदे नित्यं तस्य पुण्यफलं शृणु चान्द्रायणसहस्राणि कन्यादानशतानि च चा। अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशया अमायां पौर्णमास्यां च द्वादश्यां तु विशेषता प्रातःकाले पठे नित्यम् सर्वपापै प्रमुच्यते किं ते नाम सहस्रेणा विज्ञातेन तवार्जुना तानि नामानि विज्ञाय नरपापै प्रमुच्यते प्रथमं तु हरिं विन्द्याद् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पञ्चमं वेदगर्भं तु षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनम् कृष्णमेकादशं विन्द्याद् द्वादशं श्रीधरं तथा एतानि द्वादशनामानि विष्णुप्रोक्ते विधीयते सायं प्रातपदे नित्यं तस्य पुण्यफलं शृणु चान्द्रायणसहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशया अमायां पौर्णमास्यां च द्वादश्यां तु विशेषता प्रातःकाले पठे नित्यं सर्वपापै प्रमुच्यते